श्रीगणेशाय नमः प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन् नित्यं मायुक्कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवत्रं चतुर्धकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवरणं तथाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादसहितानि नामानि त्रिसन्ध्यम् पठेन्नरः न च विघ्नम् भयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रां मोक्षार्थी लभते गतिं जपेद्गणपतिस्तोत्रं संवत्सरेन् सिद्धिं च षड्भैर्मासैफलं लभेत् लभते नातृं सयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्व गणेशस्य प्रसादतः इति श्रीनारदपुराणे सङ्कष्टनाशनं नाम स्त्रीगणेशस्तोत्रयनाय गणदैवकाय गणाध्यक्षाय धीमहि गुणशरीराय गुणमण्डिताय गुणेशानाय धीमहि गुणाधीताय गुणाधीशाय गुणप्रविष्टाय धीमहि एकदन्ताय वक्रतुण्डाय गौरीतनयाय धीमहि गजेशानाय बालचन्द्राय श्रीगणेशाय धीमहि एकदन्ताय वक्रतुण्डाय गौरीतनयाय धीमहि गजेशानाय बालचन्द्राय श्रीगणेशाय धीमहि गानचतुराय गानप्राणाय गानान्तरात्मने गानोत्सुकाय गानमत्ताय गानोत्सुकमनसे गुरुपूजिताय गुरुदैवताय गुरुकुलत्वायिने गुरुविक्रमाय गुह्यप्रवराय गुरवे गुणगुरवे गुरुदैत्यकलक्षेत्रे गुरुधर्मसधाराध्या गुरुपुत्रपरित्रात्रे गुरुपाकण्डकण्डकाया गीतसाराय गीततत्त्वाय गीतगोत्राय धीमहि गूढुल्फाय गन्धमत्ताय गोजयप्रदाय धीमहि गुणातीताय गुणाधीशाय गुणप्रविष्टाय धीमहि एकदन्ताय वक्रतुण्डाय गौरी तनयाय धीमहि गजेशानाय बालचन्द्राय श्रीगणेशाय धीमहि एकदन्ताय वक्रतुण्डाय गौरीतनयाय धीमहि गजेशानाय बालचन्द्राय श्रीगणेशाय धीमहि गन्धगीताय ग्रन्थगेयाय ग्रन्थात्मरात्मने गीतलीनाय गीताश्रयाय गीतवाद्यपठवे गेयचरिताय गायगवराय गन्धर्वप्रियकृपे गायकादीनविग्रहाय गङ्गाजलप्रणयवते गौरीस्तनन्दनाय गौरीहृदयानन्दनाय गौरवानुसुताय गौरीगणेश्वराय गौरिप्रणयाय गौरिप्रवनाय गौरभावाय धीमहि गोसहस्राय गोवर्धनाय गोपगोपाय धीमहि नुनातीताय गुणधीशाय गुणप्रविष्टाय धीमहि एकदन्ताय वक्रतुण्डाय गौरीतनयाय धीमहि गजेशानाय बालचन्द्राय श्रीगणेशाय धीमहि एकदन्ताय वक्रतुण्डाय गौरीतनयाय धीमहि गजेशानाय बालचन्द्राय श्रीगणेशाय गणनायकाय गणदैवकाय गणाध्यक्षाय धीमहि गुणशरीराय गुणमण्डिताय गुणेशानाय धीमहि गुणादिताय गुणाधीशाय गुणप्रविष्टाय धीमहि एकदन्ताय वक्रतुण्डाय गौरीतनयाय धीमहि गजेशानाय बालचन्द्राय श्रीगणेशाय धीमहि एकदन्ताय वक्रतुण्डाय गौरीतनयाय धीमहि गजेशानाय बालचन्द्राय श्रीगणेशाय धीमहि गानचतुराय गानप्राणाय गानान्तरात्मने गाना गानोत्सुकाय गानमत्ताय गानोत्सुकमनसे गुरुपूजिताय गुरुदैवताय गुरुकुलत्वायिने गुरुविक्रमाय गुह्यप्रवराय गुरवे गुणगुरवे गुरुदैत्यकलक्षेत्रे गुरुधर्मसधाराध्या गुरुपुत्रपरित्रात्रे गुरुपाकण्डकण्डकाया गीतसाराय गीततत्त्वाय गीतगोत्राय धीमहि गूढगुल्फाय गन्धमत्ताय गोजयप्रदाय धीमहि गुणातीताय गुणाधीशाय गुणप्रविष्टाय धीमहि एकदन्ताय वक्रतुण्डाय गौरी तनयाय धीमहि गजेशानाय बालचन्द्राय श्रीगणेशाय धीमहि एकदन्ताय वक्रतुण्डाय गौरीतनयाय धीमहि गजेशानाय बालचन्द्राय श्रीगणेशाय धीमहि गन्धगीताय ग्रन्थगेयाय ग्रन्थात्मरात्मने गीतलीनाय गीताश्रयाय गीतवाद्यपठवे गेयचरिताय गायगवराय गन्धर्वप्रियकृपे गायकादीनविग्रहाय गङ्गाजलप्रणयवते गौरीस्तनन्दनाय गौरेहृदयनन्दनाय गौरवानुसुताय गौरीगणेश्वराय गौरिप्रणयाय गौरिप्रवनाय गौरभावाय धीमहि गोसहस्राय गोवर्धनाय गोपगोपाय धीमहि नवनातीताय गुणाशाय गुणप्रविष्टाय धीमहि एकदन्ताय वक्रतुण्डाय गौरी धीमहि गजेशानाय बालचन्द्राय श्रीगणेशाय धीमहि एकदन्ताय वक्रतुण्डाय गौरी धीमहि ीम विकटोत्कटसुन्दरवन्तिमुखं भुजगेन्द्रसुषदाभरणं गजनीलगजेन्द्रगणाधिपतिं प्रणतोऽस्मि मुखम् सुर सुरगणपति सुन्दरकेश ऋषि ऋषि गणपति यज्ञसमानं भव गणपति पद्मशरीरं जय जय गणपति नमस्ते गजमुखवक्त्रं गिरिजापुत्रं गणगुणमित्रं गणपतिमिषप्रियं गणपतिमिषप्रियं गणपतिमिशप्रियम् करधृतपरशुं कङ्कणपानिं कबलितपद्मरुचिं सुरपतिवन्द्यं सुन्दरनृत्यं सुरचितमणिमकुटम् प्रणमितदेहं प्रकटित तालं षड्गिरि तालमिदं तत्तत् षड्गिरितालमिदं तत्तत् षड्गिरितालमिदम् लम्बोदर वरकुञ्जासुरकृतकुङ्कुमवर्णदरं श्वेतसशृङ्गं मोदकहस्तं प्रीतिसपनफलम् नयनत्रयवर नानागणपतिदं तत्तत् तत्तत् नाणागणपतिदं तत्तत् नाणागणपतिदं धवलित जलधर धवलित चन्द्रं फणि मणिकिरणविभूषितखड्गं तनु हर हर शिव शिव गणपतिमभयं कटकटविगलित मदजल जलदित गणपतिवाद्यमिदं तत्तत् गणपतिवाद्यमिदं

अनायकैकनायकं विनाशिते भदैत्यकं न तासुभाशुनाशकं नमामि ना तं विनायकं न तेतिरातिभीकरं न वोधितार्कभास्वरं न वसुरारिनिर्जुरं न ताधिकापदुग्धरम् सुरेश्वरं निधेश्वरं गजेश्वरं गणेश्वरं महेश्वरं त्वमाश्रये परात्परं निरन्तरं समस्तलोकशङ्करं निरस्तधैर्यकुञ्जरं धरेतरोदरं वरं वरे भवत्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करोमि मनस्कृतं नमस्करोमि भास्करम् अकिञ्चनार्तिमार्जनं चिरन्तनूर्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनासभीषणं धनुञ्जयादिभूषणं कपोलधानवारणं भजे पुराणवारणं निधात कान्तिदान्तकान्तकान्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनम् हृदन्तरे निरन्तरं वसन्तमेव योगिनं तमेकदन्तमेव तं विचिन्तयामि सन्ततम् महागणेशपञ्चरत्नमादरेण योऽन्वहं प्रजल्पति प्रभातके हृदि स्मरन् गणेश्वरम् अरोघतामधूषतां सुसाहितां सुपुत्रतां समाहिताय अष्टभूतिनाम् अभ्युपैतिसुचिदात् आभ्युपैति सोचिरात् अभ्युपैति सोचिरात् मुदकरातमोदकं सदा विमुक्तसाधकं कलाधरावतंसकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते भदैत्यकं न ता सुभाशुनाशकं नमामि तं विनायकम् न तेतिरातिभीकरं नवोधितार्कभास्वरं नव सुरारिनिर्जुरं न ताधिकापदुग्धरं सुरेश्वरं निधेश्वरं गजेश्वरं गणेश्वरं महेश्वरं त्वमाश्रये परात्परं निरन्तरं समस्तलोकशङ्करं निरस्तधैत्यकुञ्जरं धरेतरोदरं तरोदरं वरं वरे भवत्रमक्षरम् कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करोमि मनस्कृतं नमस्करोमि भास्करम् अकिञ्चनार्तिमार्जनं चिरन्तनूर्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनुजयादिभूषणं कपोलधानवारणं भजे पुराणवारणम् निधातकान्तिदान्तकान्तकान्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनं हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततं महागणेशपञ्चरत्नमादरेण योऽन्वहं प्रजल्पतिप्रभातके हृदि स्मरन् गणेश्वरम् अरोघताम दधूषता सुसाहिता सुपुत्रता अभ्युपैतिशोचिरा अभ्युपैतिशोचिरा अभ्युपैती शोचिरा